श्री गणेशाय नमः। 82तमं दशकम् 82 बाणासुरयुद्धं तथा नृगशापमोक्षम्। प्रद्युम्नो रौक्मिणेयः स खलु तव कला शम्बरेणाहृतस्तम् हत्वा रत्या सहाप्तः निजपुरमहरद्रुक्मिकन्यां च धन्याम् तत्पुत्रोऽथानिरुद्धः गुणनिधिरवः द्रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना रुक्म्यपि द्यूतवैरात् बाणस्य साबलिसुतस्य सहस्रबाहोः माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वम् स्वप्नेऽनुभूय भगवन् विरहातुराभूत्। योगिन्यतीव कुशला खलु चित्रलेखा तस्याः सखी विलिखति तरुणानशेषान् तत्रानिरुद्धमुषया विदितन्निशायाम् आनेष्टयोगबलतो भवतो निकेतात्। कन्यापुरे दयितया सुखमारमन्तम् चैनं कथञ्चन बबन्धुषि सर्वबन्धौ श्रीनारदोक्ततदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः। पुरीपालश्चैलप्रियदुहितृनाथोऽस्य भगवान् समं भूतव्रातैर्यदुबलमशङ्कं निरुरुधे महाप्राणो बाणः झटिति युयुधानेन युयुधे गुहः प्रद्युम्नेन त्वमपि पुरहन्त्रा जघटिषे। निरुद्धाशे शास्त्रे मुमुहुषितवास्त्रेण गिरिशे भृता भूता भीताः प्रमथकुलवीराः प्रमथिताः परास्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डम् नवमिव बलेनाशु बिभिदे। चापानां पञ्चशत्या प्रसभमुपगते छिन्नचापेऽथ बाणे व्यर्थे याते समेतः ज्वरपतिरशनैरज्वरेत्वज्वरेण ज्ञानी स्तुत्वाथ दत्त्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तर्ज्ञानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः। बाणं नानायुधोग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लोनाशेषदोषं सपदि बुबुधुषा शङ्करेणोपगीतः। तद्वाचाशिष्टबाहो द्वितयमुभयतः निर्भयं तत्प्रियन्तं मुक्त्वा तद्दत्तमानः निजपुरमगमः सान्निरुद्धः सहोषः। मुहुस्तावच्छक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने नीलसखं विधिं वत्सस्ते ये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते। द्विजरुषा कृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। सर्वत्र श्री गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।